अचिन्त्या व्यक्तरूपाय निर्गुणाय गुणात्मने समस्त जगदाधार मूर्तये ब्रह्मणे नमः। ओम गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम गुरुचरण कमलेभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। हरि ओम श्री राम जय राम जय जय राम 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 श्री राम जय राम श्री राम जय राम जय जय राम श्री राम जय राम जय जय राम। हरि ओम सर्वेभ्यो नमो नमः। मित्राणि अयि भो मित्राणि, अद्य पुनः सूर्य सिद्धान्तस्य स्पष्टाधिकारे अस्माकं चर्चा यत्र प्रचलति तत्र भवति ग्रहाणां स्पष्टीकरण प्रक्रियायां यदि अस्माभिः भुजज्जायाः कोटिज्जायाः साधनं कथं भवेत् तद्विषयकं ज्ञानं प्राप्य अभीष्ट चापस्य आधारेण अभीष्ट ज्या साधनं कथं भवेत्, अभीष्ट ज्या साधनेन अभीष्ट ज्यायाः आधारेण अभीष्ट चापस्य साधनं कथं भवेत् इति अस्माभिः हयस्तन्दिने पठितं। लोकीय पुरुमंजी तद् श्रुतं तद् आसीत् अभीष्ट चापस्य आधारेण अभीष्ट ज्यामानं कथं भवेत्, ज्या आधारेण अभीष्ट चापमानं कथं साधयेत् इति अन्योन्याश्रित संबंधः हयस्तन्दिने अस्माभिः दृष्टः। यतो हि चापः वक्राकारः भवति, सर्वदा चापः वक्राकारः भवति, तदा वक्राकारः चापे जातस्य सरलरेखावत् यथा शरः वर्तते, धनु वर्तते, धनुष वर्तते, धनुषी या प्रत्यञ्जा वर्तते सा भवति धनुषस्य ज्या। तर्हि तत्र पूर्णज्या भवति धनुषी, परन्तु ज्योतिषशास्त्रे अर्धज्यायाः ग्रहणमेव क्रियते, न तु पूर्णज्यायाः। अर्धज्या पूर्णज्या इत्युक्ते वरितस्य एकस्मिन् पादे एकस्मिन् वृत्ते चत्वारः पादाः भवन्ति। प्रथमपादे या ज्या भवति यदि तस्य ज्यायाः चलनम् अग्रे अपि भवति इत्युक्ते यदि अग्रे तस्य दर्शनं क्रियते चेत् तदा पूर्णज्यावत् दृश्यते। पूर्णज्या ज्यार्थ पूर्णज्या अनयोः अन्तरं किं तद् उपस्थापयामि। अत्र पश्यन्तु, अत्र रक्त वर्णीय बिंदु यत्र स्थापितः अत्र पीतवर्णीय स्थापितः
अनयोः सम्मेलनेन या रेखा अत्र गता सा भवति पूर्णज्या। अत्र धनुषाकृति धनो वर्तते, धनुषः वर्तते एतस्मिन् धनुषि, तर्हि या रेखा भवति एषा रेखा भवति पूर्णज्या। परन्तु ज्योतिषशास्त्रे पूर्णज्यायाः साधनं न क्रियते, अत्र अर्धज्यायाः ज्ञानमेव क्रियते। अर्धज्याया पीतवल् रेखा अत्र कृता, यदि प्रथमपादे अस्ति तदा अर्धज्यायाः प्रथमपादे या अर्धज्या दृश्यते तस्यैव आनयनम्। यदि द्वितीयपादे अस्ति चेत् तदा द्वितीयपादे अपि एवमेव कर्तव्यम्। अधः या रेखा अस्ति तदा तस्य आनयनम्। एवमेव प्रकारेण ज्योतिषशास्त्रे अर्धज्यायाः साधनं क्रियते, न तु पूर्णज्यायाः। पूर्णज्यायाः केवल ज्ञानं भवेत्, पूर्णज्यायाः आधारेण एव अर्धज्यायाः साधनं क्रियते। यत्र कुत्रापि पूर्णज्या भवति, पूर्णज्यायाः मानद्वारा एव अर्धज्यायाः ज्ञानम् अस्माभिः परिपाल्यते, दृश्यते। अत्र अनेन किं ज्ञायते? अनेन ज्ञायते यत् ज्योतिषशास्त्रे पूर्णज्यायाः ग्रहणं नास्ति। त्रिपुतमन जी जी हाँ, ज्योतिषशास्त्रे कस्य ग्रहणं क्रियते? अर्धज्या। अर्धज्यायाः। कस्य ग्रहणं न क्रियते? पूर्णज्या। पूर्णज्यायाः। साधु साधु पठितम्। अत्र पूर्णज्यायाः साधनं क्रियते न क्रियते, अर्धज्यायाः साधनमेव अत्र भवति। अनेन तत्र अनेनैव कारणेन प्रत्येकपादस्य गणना विधि पृथक् पृथक् स्यात्। प्रत्येकस्मिन् पादे गणनायाः क्रमः पृथक् पृथक् स्यात्। प्रथमे तृतीये च पादे साम्यं, द्वितीये चतुर्थे च पादे च साम्यं। तर्हि भेदद्वयं तत्र अस्ति। भुजज्यायाः कोटिज्यायाः साधनाय, गतांशानां भुजांशानां साधनाय तत्र प्रकल्पः पृथक् स्यात्। अत्र यदि भुजज्यायाः कोटिज्यायाः यदि ज्ञानं भवति तदा भुजांशाः, कोट्यंशाः, गतांशाः, गम्यांशाः वा यदि तेषां ज्ञानं भवति तदा चापरूपेण अंशाः प्राप्यन्ते, चापात्मक अंशाः प्राप्यन्ते। अंशाः चापात्मक प्राप्यन्ते। चापात्मक अंशाः किमर्थम्? यत्र वक्राकारा या रेखा दृश्यते सा रेखा भवति चापः, सा रेखा भवति चापः। या सरल रेखा भवति सा भवति ज्या। ज्यायाः अपि अंशात्मकं भवति, कलात्मकं भवति। चापः अपि अंशात्मकं कलात्मकं भवति। अनयोः भेदः कः? चाप ज्या अनयोः भेदः कः? चापः भवति वक्राकारा, ज्या भवति सरलरेखावत्। अनयोः सर्वादौ प्रथमान्तरं भवति। तर्हि ज्या परम ज्या का भवति? परम ज्या नाम त्रयाणां राशीनां ज्या। एकस्मिन् पादे सर्वाधिक ज्या भवति त्रिज्या। त्रिज्यातः अधिकं ज्या कस्मिन्नपि पादे भवितुं नार्हति। यदि ज्यायाः साधन प्रसंगे 24 ज्यापिण्डानां मानानि उपदिष्टानि, 24 पिंडानां ज्यामानानि अत्र उपदिष्टानि। अरे 24 पिंडों का ज्यामान कहा गया है? तदा प्रथम ज्यापिण्डायाः मानं, प्रथम ज्यापिण्डस्य मानं यदुक्तं, प्रथम ज्यापिण्डस्य मानं यदुक्तं तद्भवति 25+200। द्वितीय ज्यायाः मानं भवति 49+400। एवमेव तृतीय ज्यापिण्डस्य मानं भवति 1सप्तत्याधिक 600। एवमेव क्रमेण ज्यापिण्डानां मानानि तत्र शास्त्रे सूर्यसिद्धान्ते उपदिष्टानि भवन्ति एव, अस्माभिः ज्ञायते एव। तर्हि 24 ज्या या वर्तते 24तमी
चापः या वर्तते, चापः भवति 400 अधिक पंचसहस्रं कलामितं, 5400 कला। एतद् भवति त्रयाणां राशीनां कलात्मकमानम्। अर्थात 90 अंशानां यदि षष्ठी भी संगुण्यते चेत तदा एतद् मानं भवति। तदा एतस्य एतावत् माने नाम त्रयाणां राशीनां वा 90 अंशानां ध्यानेन श्रोतव्यम्। त्रयाणां राशीनां वा 90 अंशानां वा 400 अधिक पंचसहस्र कलानां या ज्या वर्तते सा ज्या भवति अष्टत्रिंशताधिक 430 कलामितम्। एतद् भवति त्रिज्यामानं। त्रिज्यामानं 90 अंशानां मानं वा 400 अधिक पंचसहस्रम् एतस्य मानम्। अन्योः ऐक्यमेव, एतेषु मानेषु ऐक्यमेव अस्ति, अन्योः एतेषु भेदः नास्ति। यतोहि त्रयाणां राशीनाम् अंशा भवन्ति 90 अंशा, अतः त्रयाणां राशीनां या त्रिज्या उद्बोधनेन 90 अंशानां चापः यदि उच्यते चेत् तदा तदपि सः चापः अपि 90 अंशानां चापः त्रिज्या चापः अन्योः साम्यम्। एवमेव 90 अंशानां चापः 90 अंशेन विधीयमानं वृत्तं भवति दीर्घवृत्तं, महद्वृत्तं। पश्यन्तु, महद्वृत्तस्य परिभाषा लेख्या। महद्वृत्तानां लक्षणं किम्? महद्वृत्तानां लक्षणं किम् अस्ति? महद्वृत्तानां लक्षणम् अस्ति 90 अंशानां, लिख लो भाई, लिख लो, 90 अंशानाम, 90 अंश की जो चाप होगी उससे जो वृत्त बनेगा उसे ही महद्वृत्त कहते हैं। 90 अंशानाम ज्या, 90 अंशानाम वृत्तम, 90 अंशानाम कृतम वृत्तम नाम त्रिज्यावृत्तम महद्वृत्तम। त्रिज्यावृत्तमेव महद्वृत्तम अस्ति। अग्रे अग्रे टर्मिनोलॉजी अग्रे अग्रे आगच्छति, तदा तस्य ज्ञानं न भवति चेत् तदा शास्त्रे पाण्डित्यम् अस्माकं न भवति। अतः 90 अंशानां कृतं वृत्तं नाम त्रिज्यावृत्तं वा महद्वृत्तं। 90 अंशानां कृतं वृत्तं त्रिज्यावृत्तं, त्रिज्यावृत्तं भवति, तस्य अपर नाम भवति महद्वृत्तं। यत्र महद्वृत्तं पृच्छते तस्य आधारः, महद्वृत्तस्य आधारः कुत्र कस्मात् अपि स्थानात् भवितुमर्हति। यस्मात् स्थानात् तस्य गणना भवति, ततः एव तस्य निर्धारणं क्रियते एतस्य महद्वृत्तस्य नाम किम्। यथा ध्रुवस्थानात् 90 अंशानां कृतं वृत्तं नाम नाड़ीवृत्तं। ध्रुव से 90 अंश पर हमने नाड़ीवृत्त बताया था। कदम्बात् 90 अंशानां कृतं वृत्तं नाम क्रांतिवृत्तं, तो क्रांतिवृत्त बताया था। तदा एवमेव प्रकारेण त्रिज्यावृत्तानाम् अर्थात महद्वृत्तानां ज्ञानम् अस्माभिः प्राप्यते। यदि त्रिज्यावृत्तानां महद्वृत्तानां ज्ञानं भवति चेत् तदा गोलसम्बन्धी ज्ञानं सम्यक्तया भवितुमर्हति। अतः ध्यानेन श्रोतव्यं। टिप्पणी पुस्तिकायामपि लेखनीयं सूत्रं। यदि साक्षात् न लिख्यते चेत् तदा श्रुत्वा लेखनीयं, नोट्स् इत्यादिकं निर्माणं भवेत्। यतोहि परीक्षायाः कृते समीचीनं भवति तत्। अस्तु, पुनः एकवारम् अत्र ज्योतिषशास्त्रे अर्धज्यायाः ग्रहणमेव अस्ति। अर्धज्यायाः ग्रहणप्रसङ्गे एकस्मिन् पादे सर्वाधिक ज्या भवति त्रिज्या। 90 अंशानां चापः, 90 अंशानां चापः यः अस्ति, अर्थात् त्रयाणां राशीनां चापः यः अस्ति, अर्थात 400 अधिक पंचसहस्रं कलानां चापः यः अस्ति, तेषु यद् मानं वर्तते तद् मानं भवति 3438। 34 38 लिख लीजिए त्रिज्या का मान।
त्रिज्यामानम अस्ति। अब 90 अंश की चाप कहिए, 90 अंश की चाप की ज्या कहिए। 90 अंश की चाप की क्या हुई? 5400 कला, या तीन राशियों की कला, तीन राशियों की चाप, 90 अंश की चाप, 5400 कला की चाप, ये सारी एक है। तो इतनी चाप में ज्या क्या हुई? 3438। इसीलिए उसको त्रिज्या भी कह सकते हैं, नवति अंशानाम ज्या भी कह सकते हैं। चतुर्शतम अधिक पंचसहस्त्रम कलानाम चापस्य ज्या अपि भवितुमर्हति। तर्हि एतासु भेदः नास्ति, एतासु पंक्तिषु सूत्रेषु भेदः नास्ति, साम्यं वर्तते। अत्र प्रथमे पादे द्वितीये पादे च साम्यं, द्वितीये पादे चतुर्थे पादे च साम्यं। तद् चापात्मकं ज्ञानं सर्वादौ कर्तव्यम्। चापात्मकं ज्ञानम् अस्ति चेत् तदेव ज्यायाः मानं भवितुमर्हति। यदि चापः अस्ति चेत्, यदि चापः अस्ति चेत् तदेव तदेव ज्यायाः मानं भवितुमर्हति। परन्तु यदि ज्या अस्ति चेत् तदा चापस्य मानं भवितुमर्हति न वा? यदि ज्या अस्ति चेत् ज्या तु सरलरेखावत् भवति, तदा तस्य ज्ञानं भवितुमर्हति वा न वा? तद्विषयकं चित्रम् एकवारं पश्यतु, कथं कथं तस्य ज्ञानं भवितुमर्हति। एकवारं पश्यतु, अयि भो मित्राणि, पश्यतु, उपस्थापयामि। रिपोर्टमन जी जब स्क्रीन शेयर करें तो उस समय पोज कर दिया करिए। अत्र पश्यतु, अस्मिन् चित्रे अस्मिन् पश्यतु। अत्र पश्यन्तु, एतावत् एतावत् रेखा अत्र अस्माकं पार्श्वे अस्ति। एतः आरभ्य अत्र नव लिखितः, नव पर्यन्तं रेखा, अत्र सरलरेखा अस्माकं पार्श्वे अस्ति। तदा एतावत् सरलरेखा अस्माकं पार्श्वे अस्ति, तदा एतस्य आधारेण अत्र कम्पासस्य पिन्नं संस्थाप्य एवं एवं क्रियते, एवं क्रियते। तदा यावत् एषा रेखा, यावती एषा रेखा, तस्य आधारेण एतस्य वृत्तस्य निर्माणं भवति। अतः एतस्य वृत्तस्य एषा रेखा अर्धज्या भवति, अर्धव्यासः भवति, त्रिज्या भवति। पुनः एकवारं पश्यतु, पुनः एकवारं पश्यतु। अत्र मित्राणि, अत्र भवति के, अत्र बिन्दुः अस्ति, अत्र नव लिखितः, केतः आरभ्य नव पर्यन्तं रेखा अस्माभिः कृता। एषा रेखा भवति त्रिज्या, ये त्रिज्या हुई। एतस्य अपर नाम भवति अर्धव्यासः। अर्धव्यासः किमर्थं? व्यासस्य सूत्रं किमस्ति? भूकेन्द्रात् वृत्तस्य परिधिं गता, परिधि तु अत्रापि अस्ति, अत्रापि वर्तते, अत्रापि वर्तते, अत्रापि। परिधि नाम परितः या, परितः या, परितः या धी वर्तते। धी नाम बुद्धि, बुद्धि नाम रेखा, अत्र रेखा अस्ति। परितः या रेखा वर्तते सा भवति, सा रेखा भवति परिधि।
सा रेखा भवति परिधि। परिधि नाम परितः या रेखा। तर्हि वृत्तस्य या परितः रेखा, चारों तरफ से जो रेखा हुई वृत्त में, उसको परिधि कहते हैं। तो परिधि तो समझ गए। यदा परिधि स्मरणे आगच्छति तदा सूत्रं संस्थाप्यते व्यासस्य। भूकेन्द्रात् परिधिं गता विरुद्ध विरुद्ध दिशि परिधिं गता रेखा। विरुद्ध दिशि नाम यदि इतः अत्र रेखा क्रियते, परिधिं गता रेखा वर्तते इतः आरभ्य। अधापि एवमेव कर्तव्यम्। अत्र पश्यन्तु, एवं क्रियते। इतः आरभ्य एतावत् पर्यन्तं रेखा भवति। एषा रेखा परिधिं गता, केन्द्रात् परिधिं गता रेखा भवति त्रिज्या अर्धव्यास। यदि विपरीत दिशि, विरुद्ध दिशि या रेखा यस्मिन् दिशि क्रियते ततः विरुद्ध दिशि यदि रेखा क्रियते चेत् सा रेखा यदि परिधिं गता भवति तदा सा रेखा एव भवति व्यासरेखा। अर्थात् भूकेन्द्रात् वृत्तस्य उभय दिशि विरुद्ध दिशि गता रेखा भवति व्यासरेखा। व्यासरेखा तु अस्माभिः ज्ञातं। तर्हि व्यासरेखायां किं किं विशेषः कः व्यासरेखायाः कृते? व्यासरेखायाः कृते आधारभूत अस्ति सर्वादौ केन्द्रम्। अहं यत्र स्थितोऽस्मि तत्रैव केन्द्रम्। अहं यत्र स्थितोऽस्मि तत्रैव केन्द्रम्। ततः यावत् यावत् दूरे नाम यदा दिक्साधनं क्रियते तदा द्वादशंगो अंगुलशंकोः गणना क्रियते। अरे 12 अंगुल का शंकु लेते हैं, जो सॉफ्टी खाते हैं वो खाली सॉफ्टी का जो यानी शंकु, तदा द्वादशांगुल शंकु नीयते। यदि द्वादशांगुल शंकु, यदि परिधि द्वादशांगुल शंकोः परिधि यदि ज्ञायते तदा परिधि भवति द्वादशांगुल पर्यन्तम्। यदि शंकोः, अरे भाई शंकु का जो केंद्र होगा वहां से परिधि की जो रेखा ले जाओगे 12 अंगुल तो होगी। यदि दोनों दिशाओं में ले जाओगे तो वह 24 अंगुल हो जाएगी। तो व्यास हुआ 24 अंगुल और त्रिज्या या अर्धव्यास हुआ 12 अंगुल। अतः अत्र यावता केतः आरभ्य नव पर्यन्तं यावता रेखा भवति तावदेव भवति ज्या, तावदेव भवति त्रिज्या, तावदेव भवति अर्धव्यासः। अर्धव्यासं मत्वा परि परि एका वक्राकारा रेखा क्रियन्ते। केन्द्रात् यावत् शक्यं केतः आरभ्य नव पर्यन्तं सरला रेखा कृत्वा एतस्य के मध्ये कंपासस्य सूच्यां संस्थाप्य तदा परिधिं परितः रेखा क्रियते। या रेखा भवति सा रेखा भवति वृत्ताकारा रेखा, वक्राकारा रेखा। वक्राकारा रेखया आधारेण वृत्तस्य निर्माणं भवति। परन्तु अर्धव्यासः वा त्रिज्या तु सरलरेखावत्। यतोहि ज्या तु सर्वदा सरलरेखावतेव भवति, न तु वक्राकारा। परन्तु अनयोः साम्यं किमर्थम्? चापमानं तु अंशात्मकं भवति एव, परन्तु ज्यामानं तत्र ज्यामानं वा त्रिज्यामानं वा सरलरेखायाः मानं किमर्थं कलात्मक माने? तद्मानं तु योजनात्मके माने, किलोमीटर माने, क्रॉस माने भवेत् इति चिन्तनम् अस्माकं प्रचलति।
अरे भाई, जब सरल रेखा है तो आप किलोमीटर में मापोगे, मील में मापोगे, योजन में मापोगे। काहे कला विकलात्मक मान रहे हो? तत्तत् कारणम किम अस्ति? तत्तत् कारणम अस्ति यथा वक्राकारा रेखा, यथा वक्राकारा रेखा अस्ति, ततः अनुपातेन, ततः अनुपातेन एव ज्या भवति। अतः ज्यायाः कृते, त्रिज्यायाः कृते कश्चन शब्दः आंग्लभाषायाम् अस्ति। अरे त्रिज्या का मान कोई बोलेगा कितना होता है? 3438 का लग रहा हाँ, और भी कुछ कहते हैं इसको। पाई किसको कहते हैं? पाई, पाई। अरे पाई का मान क्या होता है? 180 डिग्रीज, 22/7। 22/7, हाँ, यदि 3.214। जी जी, साधु आचार्य, साधु साधु। यदि अत्र 22/7 अर्थात द्वाविंशति संख्यायां सप्तभिः विभज्यते चेत तदा परिधेः मानं भवति, परिधेः मानं भवति। परिधेः मानम अर्थात यावत रेखा, ध्यानेन श्रोतव्यम, यदि ध्यानेन श्रूयते चेत तदेव तस्य सम्यक् ज्ञानं भवितुमर्हति। अनुपातः तद् उपदिश्यते। यावता रेखा भवति सरल रेखा, यावत अर्धव्यास भवति, यावत अर्धव्यास भवति, यावता सरल रेखा अस्ति, यावत व्यासमानम् अस्ति, यावत अर्धव्यास अस्ति, यावत त्रिज्या अस्ति, ततः कियद् अनुपातेन परिधि भवति तदा 24/7 इत्यनुपातेन परिधि भवति। अरे भाई, ये अनुपात होगा क्या? जब 5400 को आप जब डिवाइड करोगे 3438 से तो 22/7 आएगा। अब देखिए कैसे करके देखते हैं एक बार, क्या या यदि ऐसा ही है या और कुछ बात। अत्र पश्यतु 1.57 अनयोः अनुपातं भवति, अनयोः अनुपातः भवति। अनयोः नाम अत्र अर्धज्या त्रिज्या अस्माभिः स्वीकृतम्। अर्धज्यायाम् अर्धव्यास व्यासरेखायां वा त्रिज्यायाम् अनुपातः कः? त्रिज्यायाम् अनुपातः कः? त्रिज्यायां परिधे अनुपातः कः? यतोहि त्रिज्या तु अर्धव्यासमेव उत्पादयति। यदि एकस्मिन् भागे यदि ततः त्रिज्यायाः आधारेण अर्धवृत्तस्य निर्माणं क्रियते चेत् तदा एतावत् अंतरं भवति 1.57। अर्थात त्रिज्या आधारेण वा अर्धव्यासस्य आधारेण यदि अर्धवृत्तस्य निर्माणं क्रियते चेत् तदा एतावत् अंतरम्। पुनः अर्धव्यासः तु द्विविधः। एक यथा पूर्वस्यां दिशि पश्चिमायां दिशि अपि अर्धव्यासः अस्ति। अतः पश्चिमायाम् अर्धव्यासः यः अस्ति तस्य आधारेण अपि एतावत् अनुपातः। पश्यन्तु, त्रिज्यामानं वा अर्धव्यासमानं परिधे अर्धपरिधेः अर्धव्यासस्य परिधेः मानम् अर्धवृत्तस्य परिधेः मानम् अनयोः मध्ये एतावत् अनुपातः अस्ति।
एतावत् अनुपातः पूर्वस्यां दिशि तावदेव भवति पश्चिमायां दिशि। अनयोः योगः क्रियते चेत् एतस्य द्विगुणं कुर्मः। यतोहि एतावत् मानं भवति परिधेः मानं। यतोहि परिधेः नाम वृत्तस्य परिधि यदि गण्यते चेत् वृत्तस्य व्यासः व्यासे तु त्रिज्याद्वयम् अस्ति, पूर्णज्या भवति, पूर्णज्या व्यासत्वेन भवति, पूर्णज्या तु व्यासत्वेन भवति, परन्तु ज्योतिषशास्त्रे अर्धज्यायाः ज्ञानम् अर्धव्यासस्य आधारेणेव अर्धज्यायाः ज्ञानम् एव अत्र अस्माभिः क्रियते ज्योतिषशास्त्रे। अत्र पश्यन्तु, यावत् मानं वर्तते कस्य अर्धव्यासस्य, तस्य अनुपातः कः, अर्धवृत्तस्य निर्माणाय अनुपातः कः, स अनुपातः वर्तते एतावत् अनुपातः 1.5570680628827 एतावत् अनुपातः अत्र अस्ति। एतावत् अनुपातः अर्धव्यासस्य आधारेणेव, पश्यन्तु, अर्धव्यासस्य आधारेण अर्थात त्रिज्यायाः आधारेण एतावत् अन्तरमस्ति, तस्य आधारेण अर्धवृत्तस्य निर्माणं भवितुमर्हति। परन्तु यदि गोलस्य निर्माणं कथं भवति, तस्य सूत्रं किमस्ति? व्यासरेखां स्थिरीकृत्य अर्धवृत्तं यदि परिभ्रम्यमाणं वृत्तम नाम गोलः, तस्यैव संज्ञा। तत्र व्यासरेखायाः आधारेण वृत्तस्य मानं, परन्तु त्रिज्यायाः आधारेण परिधेः यथा मानम् अस्ति तत्र अर्धवृत्तस्य मानं, तत्र अर्धवृत्तस्य मानं किमस्ति? अर्धव्यासरेखायाः अर्थात त्रिज्यायाः आधारेण यदि अर्धवृत्तस्य निर्माणं क्रियते चेत् तदा एतावत् अन्तरम् अस्ति, एतावत् अनुपातः। परन्तु यदि पूर्णज्यायाम् इत्युक्ते व्यासरेखायां यदि अनुपातः क्रियते चेत् व्यासः द्विगुणम् अस्ति त्रिज्यामानात्, त्रिज्यामानस्य द्विगुणं भवति। एवमेव त्रिज्यामानस्य यदि द्विगुणं किमस्ति, अत्र पश्यन्तु, द्विगुणं क्रियते। एतावत् अनुपातः अस्ति वृत्तस्य व्यासरेखा परिधि अनयोः अनुपातः, एतावत् अस्ति। परन्तु यदि त्रिज्या अर्धवृत्त त्रिज्या वा अर्धव्यास एतस्य अनुपातः यदि अर्धवृत्तस्य परिधि यावत् यदि क्रियते स अनुपातः एतस्य अर्धं भवति, एतावत् भवति। यथा तत्र स्पष्ट परिधि साधने तत्र मध्यमा परिधि भूमेः उक्ता। योजनानि शतान्यष्टौ भूकरणो द्विगुणानि तु तद्वर्गतो 10 गुणात् पदं भूपरिधिर्भवेत्। तत्रापि एतस्य समाधानम् उपस्थापितम्। अयि भो मित्राणि, तस्य अपि समाधानं तत्र उपस्थापितं। तत्र योजनानि शतान्यष्टौ, योजनानि शतानि योजनानि किमस्ति? शतानि योजनानि भवति अर्धव्यासस्य मानम्, अर्धव्यासस्य योजनात्मकं मानम्। अर्धव्यासस्य त्रिज्यायाः योजनात्मक मानं भवति 800 योजनानि। अतः तत्र किमुच्यते? त्रिज्यायाः द्विगुणं यदि क्रियते चेत् तदा भूकरणमानं भूव्यासमानं भवति। अतः तत्र योजनानि शतान्यष्टौ भूकरणो द्विगुणानि तु तद्वर्गतो 10 गुणात् पदं भूपरिधिर्भवेत्। अत्र यदा 800 योजनानि अर्धव्यासस्य मानं, त्रिज्यायाः मानं, तस्य द्विगुणं यदि क्रियते
षोडशशतानि योजनानि मानं भवति व्यासस्य, एतावत् मानं भवति व्यासस्य भूकरणस्य। यदि भूकरणं भवति, भूकरणमानं भवति षोडशशतानि योजनानि। यदि अष्टभिः गुण्यते चेत् तदा किलोमीटर माने, प्रायः किलोमीटर माने तस्य स्थितिः भवत्येव। अतः अनुपातः केवल व्यासपरिधेः अनुपातः। परिधिः नाम वृत्तस्य परिधिः भवति वा अर्धवृत्तस्य परिधिः भवति। यदि अर्थज्या आधारेण अर्धवृत्तस्य एव निर्माणं भवितुमर्हति, यतोहि पूर्वपक्षे यदि पूर्वस्मिन् दिशे यथा यदि उत्तरभागः दक्षिणभागः अत्र अस्माभिः कृतः, उत्तराक्रान्तिः दक्षिणाक्रान्तिः, उत्तरगोलः दक्षिणगोलः, उत्तरायणं दक्षिणायनं, तस्य आधारभूतः अस्ति त्रिज्या अर्धव्यास। अर्धव्यासस्य आधारेण एकस्यां दिशि अर्धव्यासरेखा याव अस्ति, तस्य आधारेण तस्मिन् दिशि एकवारं चित्रद्वारा पुनः उपस्थापयामि, तत्र मया सन्तोषः नानुभूयते। अधुना पुनः अत्र पश्यन्तु मित्राणि, अत्र पश्यन्तु। अत्र इतः आरभ्य एतावत् पर्यन्तम् अस्ति अर्धव्यासरेखा वा त्रिज्या। त्रिज्यायाः आधारेण, एतावत् त्रिज्यायाः आधारेण एतस्य निर्माणं भवति अर्धवृत्तस्य। परन्तु एषा रेखा कथम् अत्र आगन्तुं शक्यते? तथा नास्ति। परन्तु एतस्य विरुद्ध दिशि, यतोहि व्यासस्य सूत्रे तर्हि त्रिज्याद्वयं तत्र अस्ति, न तु त्रिज्या एका एव। वस्तुतः तावदेव मानम् अत्र अस्ति, अतः तस्य उपस्थापने अस्माभिः प्रायः उच्यते त्रिज्यायाः व्यासार्धेन विधीयमानं वृत्तं नाम त्रिज्यावृत्तम्। त्रिज्यावृत्तं तस्य अस्ति। वस्तुतः एषा रेखा अग्रे पूर्वस्यां दिशि तस्य गमनम् अस्ति, परन्तु अत्र आगमनाय तु तस्य एतस्याः विरुद्ध दिशि या त्रिज्या वर्तते तस्य एव गणना क्रियते। अतः एतस्य आधारेण पश्यन्तु, एकवारं पकड़िए। अरे भाई, इसको ऐसे पकड़ो ना। अत्र पश्यन्तु, एतद् त्रिज्या वा अर्धज्या। अत्र भवति
अत्रापि त्रिज्या वा अर्ध अर्धव्यास अर्धव्यास अर्धव्यासः अस्ति, त्रिज्या अस्ति, एतावत् त्रिज्या अस्ति। एतावत् त्रिज्यमानस्य आधारेण अर्धवृत्तस्य निर्माणम् अस्ति। एतस्य एतावत् त्रिज्यायाः आधारेण अर्धवृत्तस्य निर्माणम् अस्ति। एतावत् अर्धव्यासरेखायाः आधारेण अर्धवृत्तस्य निर्माणं क्रियते। परन्तु एषा रेखा विरुद्धदिशि कथं गन्तुं शक्यते? अतः व्यासस्य यद् सूत्रम् अस्ति, व्यासस्य सूत्रं किमस्ति? भूकेन्द्रात् वृत्तस्य उभयदिशि नाम विरुद्धदिशि विरुद्धदिशि परिधिं यावता रेखा भवति व्यासरेखा। व्यासरेखायाः कृते त्रिज्याद्वयं विरुद्धदिशि क्रियते। अतः एषा अर्धव्यासरेखा, एषा त्रिज्यारेखा याः आधारेण एतस्य निर्माणं भवति। एतस्य अनुपातः 1.54, एतस्य अनुपातः अपि 1.54। यदि अनयोः योगः क्रियते चेत् तदा 3.14। अग्रे अपि अस्ति किमपि। एतदेव मानमस्ति 22/7। एतस्य अर्धं भवति, एतस्य 22/7 डिवाइडेड बाय 2। एतस्य मानस्य यदि अर्धं क्रियते तदा भवति त्रिज्यामानम् अर्धव्यासस्य मानं। तदा परिधि व्यासयोः सम्बन्धः भवति। परिधि व्यासयोः सम्बन्धः भवति 22/7। 22 इत्यस्मिन् सप्तभिः विभज्यते सति। परन्तु यदि अर्धवृत्तस्य परिधि अर्धव्यासस्य अनुपातः गण्यते चेत् तदा स अनुपातः भवति एतस्य अर्धं 22/7 इत्यस्य द्विसङ्ख्यायां भागः दीयते। तदा एतावत् मानमस्ति त्रिज्यायाः अर्धव्यासस्य आधारेण या परिधि अर्धं परिधि वृत्तस्य अर्धपरिधि अस्माभिः निर्मितः तस्य मानं। परन्तु अत्रापि तद्वदेव एषा त्रिज्यारेखा यस्मिन् दिशि अस्ति ततः विरुद्ध दिशि एषा त्रिज्यारेखा अर्धव्यासरेखा वा। अतः यदि वृत्तस्य ज्ञानं क्रियते चेत् अत्र पश्यन्तु। अयि भूमित्राणि, अत्र इतः आरभ्य एतावत् पर्यन्तम् एषा रेखा वर्तते व्यासरेखा। इतः आरभ्य एतावत् पर्यन्तं रेखा वर्तते व्यासरेखा। क्योंकि व्यासरेखायाः नियमः अस्ति। नियमः कः? केन्द्रात् भूकेन्द्रात् वा केन्द्रात् परिधिं गता विरुद्ध दिशि परिधिं गता रेखा व्यासरेखा भवति। एषा रेखापि व्यासरेखा, एषा रेखापि व्यासरेखा। तस्य कृते नियमः अस्ति, केन्द्रात् गम्यमाना रेखा भवेत्,
परिधिं गता रेखा भवेत्, उभय विरुद्ध दिशि परिधिं गता रेखा भवेत्। अतः विरुद्ध दिशि इत्यस्य अभिप्रायः किं? तत्र व्यासस्य अर्धं त्रिज्या भवति, अर्धव्यासः भवति। अतः त्रिज्या वा अर्धव्यासः केवल अर्धवृत्तस्य निर्माणं कर्तुं शक्यते, न तु वृत्तस्य। यदि एकस्य त्रिज्यायाः आधारेणेव, एकस्य अर्धव्यासस्य आधारेणेव वृत्तस्य निर्माणं क्रियते चेत् तदा व्यासरेखायाः औचित्यमेव नास्ति। अतः व्यासरेखायाः औचित्यम् अस्ति। तत्र कारणं किं? यतोहि यथा त्रिज्या रेखा, यथा अर्धव्यासरेखा भवति, ततः द्विगुणं यदि क्रियते चेत् तदैव व्यासमानम्। अतः परिधि व्यासयो यथानुपातः तस्य अर्धम् अनुपातः भवति त्रिज्या अर्धव्यासयो, त्रिज्या अर्धवृत्तस्य परिधयोः मध्ये। तेनैव प्रकारेण अर्धव्यासस्य त्रिज्यायाः परिधेः व्यासस्य सम्यक् ज्ञानं भवितुमर्हति। यदि एतस्य सम्यक् ज्ञानं भवति चेत् तदैव अग्रे गन्तुं शक्नुमः, अन्यथा अग्रे गतिः अस्माकं न भवति। यतोहि अनुपातः यथा ग्रंथे लिखितः तद्वत् एव गृहीतं तथा नास्ति। अरे भाई, लकीर का फकीर नहीं बनना है धवल बाबू, समझ रहे हो? धवल जी सुन रहे हैं कि नहीं? परिधि व्यासयो एव संबंध नास्ति। ये दिख भी रहा है कि नहीं? अच्छा, परिधि व्यासयो एव संबंध नास्ति। अर्धव्यास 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 अर्धवृत्तयोः अपि तत्र अनुपातः अस्ति। तेनैव अनुपातेन व्यासपरिधि संबंधस्य ज्ञानं भवितुमर्हति। यथा यथा भूकरणमानं भूव्यासमानं प्रसंगे अस्माभिः पूर्वमेव श्रुतं। किं श्रुतं? तत्र अस्माभिः श्रुतं योजनानि शतान्यष्टौ भूकरणो द्विगुणानि तु तद्वर्गतो 10 गुणात् पदं भूपरिधिर्भवेत्। तत्रैव पूर्वमेव अस्माकं कृते संकेतः प्राप्तः। अत्रापि संकेतः मया कृतः। तत्र ध्यानेन श्रोतव्यम्। यदि अर्धव्यासस्य वा त्रिज्यायाः आधारेण संपूर्ण वृत्तस्य निर्माणं क्रियते चेत् तदा व्यासरेखायाः संकल्पना कथम् आयाति? अतः तस्मिन् वृत्ते त्रिज्याद्वयम् अर्धव्यासद्वयम् अस्ति। अर्धव्यास त्रिज्यारेखा यस्यां दिशि अस्ति ततः विरुद्ध दिशि अपि तावता एव रेखा विरुद्ध दिशि अपि। अतः यथा उत्तर दक्षिणस्य भेदः यदा क्रियते तत्रापि एषा रेखा यदि पूर्व प्राक् पश्चिम अनयोः अन्तरं क्रियते चेत् तदेव तस्य भेदः। यतोहि मेषादारभ्य कन्यान्तम् अर्धवृत्तं भवति मित्राणि। मेषादारभ्य कन्यान्तं यदि सायं सूर्यः अस्ति चेत् तदा देवानां दिनं राक्षसानां रात्रि। यदि तुलादितः मीनान्तं यदि सायं सूर्यः स्यात् तदा देवानां कृते रात्रि राक्षसानां कृते दिनं च भवति। एवमेव तत् इतोपि भागद्वयं क्रियते। भागद्वयं नाम मकरादितः मिथुनान्तं यदि सायं सूर्यः मकरादितः मिथुनान्तं भवेत् तदा उत्तरायणं। यदि सायं सूर्यः कर्कादितः धन्वान्तं यदि भवति चेत् तदा दक्षिणायनम्। तत्रापि भागद्वयं क्रियते। तत्र या रेखा भागद्वयं करोति सा रेखा भवति व्यासरेखा। यदि व्यासरेखा अस्ति चेत् तदा किं ज्ञायते? अस्यां व्यासरेखायाम् अर्धव्यासद्वयम्
अर्थात त्रिज्याद्वयम् परन्तु पृथक् पृथक् तस्य ज्ञानं भवितुमर्हति। पृथक् पृथक् नाम वृत्तस्य चत्वारः पादाः, प्रत्येक पादस्य कृते गणनायाः क्रमः भुजज्यायाः साधनं वा भवतु कोटिज्यायाः साधनं वा भवतु, तस्य कृते पृथक्तया सूत्रम् अत्र उपस्थापितम्। अत्र अनेन प्रकारेण भूव्यासयोः सम्बन्धः भूमेः परिधेः व्यासयोः सम्बन्धः अर्धव्यास वा त्रिज्यायाः आधारेण अर्धवृत्तस्य सम्बन्धः अत्र मया उपस्थापितः। अनेन प्रकारेण किमर्थम् अर्धज्यायाः ग्रहणमेव अस्ति तस्य समाधानम् अत्र मया उपस्थापितम्। किमर्थम् अर्धज्यायाः ग्रहणमेव अस्ति, पुनज्यायाः ग्रहणं किमर्थं नास्ति? यतोहि यदि उत्तरायणं तस्य ज्ञानं क्रियते चेत् तदा अर्धज्यायाः अपेक्षिता, तदा तत्रापि पादद्वयम् अस्ति, पुनज्यायाः आधारेण तस्य सम्यक् ज्ञानं न भवति। अनेनैव प्रकारेण सर्वाधिक प्रचलिता रेखा वर्तते त्रिज्या रेखा। अर्धव्यासस्य प्रयोगः कदाचित् न्यूनमेव, परन्तु त्रिज्या शब्दस्य प्रयोगः बहुधा तत्र ज्योतिषशास्त्रे अस्माभिः दृष्टम्। तत्र त्रिज्यायाः मानं किम्? त्रिज्यायाः मानम् अस्ति 3438 एतावत् मानम् अस्ति। तदा योजनात्मक मानं किम् अस्ति? त्रिज्यायाः 800 योजनानि अस्ति। तदा व्यासस्य मानं किम् अस्ति? व्यासस्य मानम् अस्ति 1600 योजनानि। भूकर्णस्य मानं, भूव्यासस्य मानं, तत्रैव भूपरिधिमानमपि उक्तम्। भूपरिधिमानं वृत्तस्य व्यासरेखा आधारीकृत्य वा अर्धव्यासस्य आधारेण त्रिज्यायाः आधारेण यावता अर्धभागेन परिधि निर्मिता। अपरस्यां दिशि त्रिज्या वा अर्धव्यासरेखायाम् आधारेण यावत् अर्धवृत्तस्य निर्माणं भवति, तयोः सम्मिल्य व्यासरेखा तु आगच्छति एव। व्यासरेखा अत्र उपस्थापिता। योजनानि शतान्यष्टौ भूकरणो द्विगुणानि तु 1600 योजनानि भवति। 1600 योजनानि भवति भूव्यासरेखा, भूकरणं। परन्तु परिधि कः? परिधिमानं तत्र उक्तं। परिधिमानं किमस्ति? परिधिमानं तत्र उक्तं तद्वर्गतो 10 गुणात् पदं भूपरिधिर्भवेत्। भूकरणस्य भूव्यासस्य वर्गं कृत्वा 10 भी संगुण्य यदि पदं क्रियते चेत्, अंडररूट क्रियते चेत्, वर्गमूल क्रियते चेत् तदा परिधेयमानम् आयाति। एकवारं तत्र गणितद्वारापि पश्यामः। योजनानि भवन्ति 800 योजनानि भवति अर्धव्यासमानं योजनात्मकमानम्। एतस्य द्विगुणं क्रियते। 1600 योजनानि। 1600 योजनानि किम् अस्ति? एतद् मानम् अस्ति भूकरणस्य मानं, भूव्यासस्य मानं। भूमेः अर्धव्यासस्य वा त्रिज्यायाः मानम् अस्ति 800 योजनानि। तस्य द्विगुणम्, अर्धव्यासस्य द्विगुणं भवति व्यासः, त्रिज्यायाः द्विगुणं भवति व्यासः। अत्र व्यासरेखा वा भूकरणः, भूकरणमानम् अस्ति 1600 योजनानि। एतस्य वर्गं क्रियते। एतस्य वर्गं क्रियते। वर्गं नाम एतस्य एतेन सह गुणा। तदा एतावत् मानम् अस्माकं पार्श्वे अस्ति 25,60,000 षष्टिसहस्राधिक
पंचविंशतिलक्षमितम् एतद् भवति भूकरणस्य वर्गः। भूकरणस्य वर्गे 10 भी गुण्यते। अब 10 से गुणा कर देंगे। अब क्या बना, ध्यान पश्यन्तु। अर्धव्यासस्य द्विगुणं व्यासः। अर्धव्यासस्य व्यासः किमस्ति? 800 योजनानि। तत् पुनः एकवारम् उपस्थापयामि। एतस्य द्विगुणं कृत्वा पुनः एतस्य द्विगुणं कृत्वा पुनः एतेन सह गुण्यते। 800 इत्यस्य द्विगुणं भवति 1600। 1600 इत्यस्य पुनः 1600 इत्यनेन गुण्यते, पुनः 10 भी गुण्यते। तदा संख्या किं भवति? संख्या भवति 6 लक्ष अधिक 5 क्षमामि 650 लक्ष अधिक 2 कोटि। 650 अधिक 2 कोटि इत्यस्मिन् संख्यायाम् एतस्य पदं क्रियते। पदम नाम वर्गमूलम्। एषा संख्या पुनः स्थापनीया वर्तते। अतः अत्र अंडररूट कदाचित् नास्ति अत्र, परन्तु अन्यस्मिन् कैलकुलेटर मध्ये अस्ति। सर्वेषां यन्त्रे मोबाइल मध्ये गूगल प्ले स्टोर मध्ये एका विशिष्टा एप्लिकेशन् वर्तते एतस्य गणिताय क्रियते। अत्र पश्यन्तु। अरे सम्मुखे एतदेव अस्ति मित्राणि। सौभाग्यात् अस्माकं सौभाग्यात् 1600 इत्यस्य वर्गः क्रियते, अर्थात भूकरणस्य वर्गः क्रियते। भूकरणस्य वर्गं कृत्वा 10 भी गुण्यते। 10 भी गुण्यते सति संख्या किम् अस्ति, किम् आसीत्? 650 लक्षाधिक 2 कोटि संख्या आगता आसीत्। तस्य वर्गमूल क्रियते, अंडररूट क्रियते। यदि अंडररूट क्रियते चेत् तदा 5059.64। अत्र 64 स्थाने यदि 50 न्यूना संख्या आसीत्, अत्र 64 स्थाने यदि 49 आसीत्, तदा तस्य त्यागः कर्तुं शक्यते। यदि पूर्ण अंकः स्वीक्रियते चेत् तदा तस्य स्थाने शून्यं स्वीकर्तुं शक्नुमः। परन्तु अत्र 64 वर्तते। 64 तु 100 इत्यस्य अर्धाधिकम्। यदि दशमलव पश्चात् अंकद्वयं यदि 100 अंकात् अर्धाधिकम् अस्ति चेत् तदा एकस्य ग्रहणं कर्तुं शक्नुमः। तत्र सूत्रे लिखतु टिप्पणी पुस्तिकायाम्, अर्धं वा अर्धाधिकं ग्राह्यं रूपम। जब आधा या आधे से ज्यादा दशमलव के बाद होगा, आधा किसका? 100 का आधा 50 होता है। या तो 64 की जगह 50 हो, या 50 से ज्यादा हो। अत्र चतुर्षष्ठी अस्ति, अतः अर्धाधिकम् अस्ति, अतः एकस्य ग्रहणं कर्तुं शक्यते। यदि दशमलव पश्चात् या संख्या अस्ति तस्य त्यागः यदि क्रियते चेत् तदा एक अंकस्य ग्रहणं कृत्वा एव तस्य त्यागः कर्तुं शक्नुमः। यदि तस्य त्यागः न क्रियते तदा समीचीनं, परन्तु यदि तस्य त्यागः क्रियते चेत् तदा किं कर्तव्यं? तदा चतुर्षष्ठी मानं यदस्ति तस्य स्थाने एकस्य ग्रहणं कृत्वा अत्र 59 संख्यायां योज्यते। तदा किम् अस्ति? 5060 अर्थात 6+500 संख्या आयाति। परन्तु अयि भो मित्राणि, यदि सूर्यस्य सिद्धान्तस्य पंचांग निर्माणं कर्तुम् इच्छा अस्ति चेत् तदा
यथा यदमानम अस्माकं सम्मुखे अस्ति तद्वत् गृहीतव्यम इति शास्त्रवचनम। अरे थोड़ा सा मिलता नहीं है, कुछ कला विकला का अंतर आ जाता है ग्रह स्पष्टीकरण में। जब इस तरह से त्याग करोगे, यदि 64 स्थाने शत संख्यायाः ग्रहणं क्रियते तदा अनयोः मध्ये 36 नाम षट्त्रिंशत् सप्तत्रिंशत् इत्यस्य अधिकम। अरे भैया थोड़ा मान ज्यादा ले लिया हमने। जब 5059 की जगह 5060 लेंगे, क्यों 5060 लिया? क्योंकि 64 आधे से ज्यादा है, इसीलिए एक बढ़ा लिया। तो तत्र दोषः कहा, वस्तुतः दशमलव पश्चात यदमानम अस्ति तदमानम शत संख्यातः यावत् न्यूनम अस्ति तावदेव अंतरम सर्वत्र एव तस्य प्रयोगः अस्ति। अरे भाई थोड़ा थोड़ा करके बहुत हो जाता है, बूंद बूंद से सागर भरता। Counting of nearest. जी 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 आचार्य। वो बड़ा हो बड़ा बन जाता है। हाँ, अनेनैव कारणेन अनेन कारणेन ये पंचांग निर्मातारः अस्ति सूर्य सिद्धान्ताधारीकृत्य ये पंचांग निर्माणं कुर्वन्ति। ते 5059 स्थाने 59.6442562691 इतः स्थाने अन्यत् किमपि स्वीकुर्वन्ति 5060। तदा तत्र अनयोः मध्ये किञ्चित् अन्तरमस्ति। तद् अन्तरं वारं वारं गुणित्वा वारं वारं योजनेन वारं वारं विशोधनेन तस्य ह्रासः वृद्धिश्च कला विकलां वा अंशात्मकं मानं धरितुं शक्यते। अतः तत्र ध्यानं देयम्। स्वल्पान्तरात् कस्यापि ग्रहणम् अभवतु। यथा यस्मिन् काले पंचांगानां सारणी निबद्धा मकरंद सारणी यस्मिन् काले निर्मिता, तत्र कदाचित् महता परिश्रमेण एव तद् कार्यं भवितुम् अर्हति। अतः तस्मिन् काले यथा अस्माकं पार्श्वे अधुना यन्त्रम् अस्ति, साक्षात् एव तस्य प्रकटीकरणं कर्तुं शक्नुमः। शृङ्गेरौ एते आचार्यः वर्तन्ते। शृङ्गेरीतः मुरलीकृष्ण आचार्यः कदाचित् अस्माकं मध्ये आसीत्। तर्हि ते आचार्याः केन्द्रीय संस्कृत विश्वविद्यालयस्य राजीव गांधी परिसरं वर्तते। राजीव गांधी परिसरं शारदायाः मां शारदायाः मठ तत्र विद्यते। शंकराचार्य अपि तत्र विद्यन्ते। तेषां सानिध्ये राजीव गांधी केंद्रीय संस्कृत विश्वविद्यालय से राजीव गांधी परिसरम् अस्ति। तस्मिन् परिसरे मुक्त स्वाध्याय पीठस्य अध्ययनं ये कुर्वन्ति, ये ज्योतिष आचार्यं कुर्वन्ति, तेषां कृते ये मार्गदर्शकाः, ये अधिकारिणः वर्तन्ते, ते एव मुरलीकृष्ण महोदय टी मुरलीकृष्ण महोदयाः, ते एव अस्मासु मध्ये आसीत्। तर्हि ते बहु समीचीनतया पाठयन्ति। तेषां महत् योगदानम् अस्ति मुक्त स्वाध्याय पीठे। तर्हि तेषाम् उपकारः बहुषु छात्रेषु वर्तन्ते। तेषां पाण्डित्यमपि मया दृष्टं। महान् सन्तोषः जायते। तं प्रति प्रणामाञ्जलिं निवेदयामि। अस्मासु मध्ये ते आगताः। अत्र एतद् दायित्वं सर्वेषां वर्तते। यथा अस्माभिः यत्किमपि पठितं तस्य अध्यापनं भवेत्। यदि छात्रः अस्ति न वा चिंता मास्तु, स्वमेव पाठयतु, स्वान् स्वमेव पाठयतु। अरे अपने आप को पढ़ाना होगा, कदम बढ़ाकर चलना होगा, आगे बढ़ना हो, निरंतर आगे बढ़ना होगा, कदम बढ़ा के चलना होगा। जब आपके पास दूसरा कदम नहीं है तो अपने ही दोनों पांव से चलना हो। यदि छात्रः अस्ति चेत् तदा तं पाठयतु। यदि छात्रः नास्ति, अरे मम बालकस्य कृते वा मम भ्रातृजायाः कृते, मम अनुजायाः कृते एतद् उपयोगी नास्ति, तदा कथं भो?
रोक दीजिए रिपुदमन जी रिकॉर्डिंग। रिपुदमन जी। ओम सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति।